श्रीं ह्रीं श्रीं श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीघ्यं श्रीनिवासं सदा स्मरामि। ॐ श्रीं ह्रीं श्रीं श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीघ्यं श्रीनिवासं सदा स्मरामि। ॐ श्रीं ह्रीं श्रीं श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीघ्यं श्रीनिवासं सदा स्मरामि। ॐ श्रीं ह्रीं श्रीं श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीघ्यं श्रीनिवासं सदा स्मरामि। ॐ श्रीं ह्रीं श्रीं श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीघ्यं श्रीनिवासं सदा स्मरामि। ॐ श्रीं ह्रीं श्रीं श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीघ्यं श्रीनिवासं सदा स्मरामि। ॐ श्रीं ह्रीं श्रीं श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीघ्यं श्रीनिवासं सदा स्मरामि। ॐ श्रीं ह्रीं श्रीं श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीघ्यं श्रीनिवासं सदा स्मरामि। ॐ श्रीं ह्रीं श्रीं श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीघ्यं श्रीनिवासं सदा स्मरामि। ॐ श्रीं ह्रीं श्रीं श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीघ्यं श्रीनिवासं सदा स्मरामि। ॐ श्रीं ह्रीं श्रीं श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीघ्यं श्रीनिवासं सदा स्मरामि।